वदामि अनुवदतु बालकः बालकः चषकः चषकः चमसः चमसः स्यूतः स्यूतः दन्तकूर्चः दन्तकूर्चः वृक्षः वृक्षः दन्तफेनः दन्तफेनः सुधाखण्डः सुधाखण्डः दीपः दीपः शिलाखण्डः शिलाखण्डः विद्यालयः विद्यालयः आसन्दः आसन्दः कलशः कलशः सुवासः सुवासः शुनकः शुनकः पाचिका पाचिका पीठिका उत्पीठिका मञ्जूषा मञ्जूषा माला माला अग्निपेटिका अग्निपेटिका द्रोणी द्रोणी दूरवाणी दूरवाणी आर्जनी मार्जनी कर्तरी कर्तरी अंगुली अंगुली हस्तघटी हस्तघटी कूपी कूपी लेखनी लेखनी अंकनी अंकनी सम्मार्जनी सम्मार्जनी बालकः कः बालकः सः बालकः रामः सः रामः गोपालः सः गोपालः बालकः सः बालकः चषकः सः चषकः उत्तमं सः चषकः कः चषकः सः चषकः बालकः सः बालकः उत्तमं चमसः सः चमसः स्यूतः सः स्यूतः दन्तकूर्चः सः दन्तकूर्चः उत्तमं वृक्षः सः वृक्षः दन्तफेनः सः दन्तफेनः सुधाखण्डः सः सुधाखण्डः दीपः सः दीपः शिलाखण्डः सः शिलाखण्डः विद्यालयः सः विद्यालयः आसन्दः सः आसन्दः कलशः सः कलशः सुवासः सः सुवासः शुनकः सः शुनकः बालकः कः बालकः सः बालकः बालिका सा बालिका पाचिका सा पाचिका उत्पीठिका सा उत्पीठिका उत्तमं सा उत्पीठिका पाचिका उत्पीठिका मंजूषा का मंजूषा सा मञ्जूषा उत्तमं माला सा माला अग्निपेटिका सा अग्निपेटिका पार्वती सा पार्वती जननी सा जननी द्रोणी सा द्रोणी उत्तमं दूरवाणी सा दूरवाणी मार्जनी सा मार्जनी कर्तरी सा कर्तरी अंगुली
सा अंगुली हस्तघटी सा हस्तघटी कूपी सा कूपी लेखनी सा लेखनी अंकनी सा अंकनी सम्मार्जनी सा सम्मार्जनी रामः सः रामः गोपालः सः गोपालः विद्यालयः सः विद्यालयः ग्रन्थालयः सः ग्रन्थालयः आसन्दः सः आसन्दः बालिका सा बालिका पेटिका सा पेटिका शाला सा शाला मापिका सा मापिका जननी सा जननी लेखनी सा लेखनी मार्जनी सा मार्जनी नदी सा नदी आसन्दः सः आसन्दः विद्यालयः सः विद्यालयः माला सा माला दूरवाणी सा दूरवाणी पुस्तकम् तत् पुस्तकम् उत्तमम् मन्दिरम् तत् मन्दिरम् पुष्पम् तत् पुष्पम् दण्डः सः दण्डः प्रकोष्ठः सः प्रकोष्ठः शाला सा शाला राधा सा राधा लेखनी सा लेखनी वस्त्रम् तत् वस्त्रम् उपनेत्रम् तत् उपनेत्रम् उत्तमं सम्यक् वाक्यं वदति वा सः सा तत् आम् हम्म, सः रामः उत्तमं सः स्यूतः उत्तमं सः आसन्दः उत्तमं सा कूपी उत्तमं सा शाला उत्तमं तत् मन्दिरम् उत्तमं सः शिक्षकः सम्यक् सा छात्रा समीचीनं तत् गृहम् उत्तमं सा द्रोणी उत्तमं सः स्यूतः उत्तमं सम्यक्